હું વિધિ જાની. હું કવિશ્રી દાદ સરકારી વિનયન અને વાણિજ્ય કોલેજમાં BSM 6માં અભ્યાસ કરું છું. હું આજે ગીતા જયંતિ નિમિત્તે શ્રીમદ ભગવદ્ ગીતાના અમુક શ્લોકોનો ગાયન કરવાનો પ્રયાસ કરું છું. निर्माण मोहाजित संग दोषा अध्यात्म नित्या विनिवृत्त कामा द्वंद्वैर्विमुक्ता सुख दुख संगे गच्छन्त्य मूढ़ा पदमव्ययं तत्. गामाविश्य च भूतानि धारयाम्यहमोजसा पुष्णामि चौषधी सर्वा सोमो भूत्वा रसात्मकः. सर्वस्य चाहं हृदि सन्निविष्टो मत्स्मृति ज्ञानम् अपोहनं च वेदैश्च सर्वैरहमेव वेद्यो वेदान्तकृद्वेदविदेव चाहम्. अहं विश्वानरो भूत्वा प्राणिनां देहमाश्रितः पानपानं समायुक्तः पचाम्यन्नं चतुर्विधम्. वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णान्यन्यानि संयाति नवानि देहि. जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्म मृतस्य च तस्मात् परिहार्येऽर्थे न त्वं सूचितुमर्हसि. आपूर्यमाणम् अचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्यत् तदत्वकामा प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी. तानि सर्वाणि संयम्य युक्त आसीत् मत्परः वशे हि यस्य इन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता. यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानम् अधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय